बभूवते तनोः शिवासरव्या यातपतया नो रुद्रमडयां याते रुद्रशिवातनो रघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिसन्तापिजाकसीः यामिषं गिरिसन्तहस्ते बिभर्षस्तवे शिवाङ्गरत्रतां गुरुमाहिकं सेपुरुषं जगदो शिवेन वचसात्वा गिरिसाच्चापधामसि यथा नः सर्वमिज्जगदक्ष्मकं समना असदो अध्यभोजदति वक्ता प्रथमो दैव्योऽभिषक् अहीकस्य सर्वाञ्जन्भयन् सर्वाश्च यातु धान्यः अव्युक्तकेशाय नमः सहस्राक्षाय च शतधन्वने च नमो गिरिसाय च विपिष्टाय च नमो मेधुष्टमाय चेशमते च नमो रस्वाय च वामनाय च नमो बृहदे च बर्हीयसे च नमो वृद्धाय लिङ्गम् कनकमहामणिभूषितलिङ्गम् फणिपतिवेष्टितशोभितलिङ्गम् तत्प्रणमामि पार्वतीपतये हर हर महादेव घोरेभ्यो घोरेभ्यो घोरघोरधरेभ्यः